सर्वे वै देवा देवादेवीमुपतस्थुः कासि त्वं महादेवीति साब्रवीत अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यञ्चाशून्यञ्च अहमानन्दानानन्दौ अहं विज्ञाना विज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहम् पञ्चभूतान्य पञ्चभूतानि अहम् अखिलं वेदोहम वेदो विद्याहम अवेदो हम विद्या हम अविद्या हम अजा हम अनजा हम अधस्तो अहम् रुद्रे भिरवसु अहमिन्द्राग्नि अहमश्विनावुभौ अहं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणौ हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रीसङ्गमनीवसूनां प्रथमायज्ञियानाम् अहं सुवेपितरमस्य मूर्धन् मम यो निरप्सवन्तः समुद्रे य एवं वेद सदैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता तामग्निवर्णान्तपसाज्ज्वलन्तीं वैरोचनीं कर्मफलेषु दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाशयित्र्यैते नमः देवीं वाचमजनयन्तदेवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रेशमूर्जन् कालरात्रीं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्ष दुहितरन्नमामः पावनां शिवाम् महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिरिह्यजनिष्टदक्षया दुहिता तव तान्देवा भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहाहसा मातरिश्वा पुनर्गुहा पुनर्गुहासकला मायया च पुरूच्यैषा विश्वमातादिविद्योम् एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद सशोकन्तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे पा, असोमपाश्च सैषा यातुधाना असुरा रक्षांसि पिशाचायक्षाः सिद्धाः सैषा सत्त्वरजस्तमांसि सैषा ब्रह्मविष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतींषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यम् पापापारिणी दी भुक्तिदिनीं अनंताजयांशुदा शरण्यांशिव शिवां वियदीकार संयुक्त वीति समित अर्धेन्दुसी तंदिया बीजों सर्वासाधकंकाक्षर ब्रह्म यतय शुद्धचेतसा ध्यायन्ति परमानन्दमयाज्ञानाम्बुराशयः षष्ठं वक्त्रसमन्वितम् सूर्यो वामश्रोत्रबिन्दुसंयुक्तष्टातृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चे नवारणकोर्णस्यान्महदानन्ददायकः हृत्पुंडीक्यस्था सूर्य सौम्यां पाशाकुशरां सौम्याभय त्रिनेत्रां रक्तवसनां भक्तकां भजे नमां महादेवीं महाभयिनानाशिनी महादुर्ग प्रशमनीं महाकारुण्यूं

एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्तालक्षाजैका नैकेति मन्त्राणां मातृका देवी शब्दानाञ्ज्ञानरूपिणी ज्ञानानाञ्चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरन्नास्ति सैषा दुर्गा प्रकीर्तिता दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदमथर्वशीर्षं योधीते स पञ्चाथर्वशीर्षजपफलमाप्नोति इदमथर्वशीर्षमज्ञात्वा स्थापयति शतलक्षं प्रजप्त्वापि सोर्चासिद्धिं विन्दति शतमष्टोत्तरञ्चास्य पुरश्चर्याविधिस्मृतः दशवारं पठे दियस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरति महादेव्याः प्रसादतः सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीयसन्ध्यायाञ्जप्त्वा वाक्सिद्धिर्भवति नूतनायाम् प्रतिमायां जप्त्वा देवतासान्निध्यम् भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्याम् महादेवी सन्निधौ जप्त्वा महामृत्युन्तरति स महामृत्युन्तरति य एवं वेद इत्युपनिषत् श्रीजगदम्बार्पणमस्तु